श्रीमद्वाग्भट विरचितम् अष्टाङ्गहृदयं सूत्रस्थानं चाप्टर् 3 ऋतुचर्या अध्यायः। श्लोकः मासैर्द्विसङ्ख्यैर्मागाद्यैः क्रमात् षड्ऋतवः स्मृताः शिशिरो अथ वसन्तश्च ग्रीष्मो वर्षा शरद्धिमाः शिशिराद्यास्त्रिभिस्तैस्तु विद्यादयनमुत्तरम् आदानं च तदा धत्ते नृणां प्रतिदिनं बलम्। समासः द्वे संख्ये येषां तेषां भावाः तैः द्विसंख्यैः माघः आदौ येषां तेषां भावः तैः माघाद्यैः षड् च ते ऋतवः च षड् ऋतवः वर्षा च शरच्च हिमः च वर्षा शरद्हिमाः द्वन्द्वसमासः। शिशिरः आदौ येषां तेषां भावाः तैः शिशिराद्याः दिनं दिनं प्रति प्रतिदिनं। सन्धिः तैः प्लस् तु तैस्तु विसर्गसन्धि विसर्जनीयस्य सः। विद्याद् प्लस अयनं विद्यादयनं जश्च संधिः झलां जशो अन्ते अयनं प्लस उत्तरम् अयनमुत्तरं संयोग संधिः। आदानं प्लस च आदानं च अनुस्वार संधिः मो अनुस्वारः। नृणां प्लस प्रतिदिनं नृणां प्रतिदिनं अनुस्वार संधिः मो अनुस्वारः। प्रतिदिनं प्लस बलम प्रतिदिनं बलम अनुस्वार संधिः मो अनुस्वारः। तदा प्लस आदत्ते तदा दत्ते सवर्ण दीर्घ संधिः अक सवर्णे दीर्घः। संधि इनसाइड समासः षड् प्लस ऋतवः षड् ऋतवः जश्च संधिः झलां जशो अन्ते। माघः प्लस आद्यैः माघाद्यैः सवर्ण दीर्घ संधिः। शिशिर प्लस आद्याः शिशिराद्याः सवर्ण दीर्घ संधिः अक सवर्णे दीर्घः। शरत् प्लस हिमाः शरद्धिमाः पूर्व सवर्ण संधिः जयो हो अन्यतरस्याम्। अंतर्लिंग विभक्ति वचनानि मासैः अकारांत पुल्लिंग तृतीय विभक्ति बहुवचनम्। द्विसंख्यैः अकारांत पुल्लिंग तृतीय विभक्ति बहुवचनम्। माघाद्यैः अकारांत पुल्लिंग तृतीय विभक्ति बहुवचनम्। क्रमाद् अव्ययः षड् ऋतवः अकारांत पुल्लिंग प्रथम विभक्ति बहुवचनम्। शिशिराद्याः अकारांत पुल्लिंग प्रथम विभक्ति बहुवचनम्। शिशिरः अकारांत पुल्लिंग प्रथम विभक्ति एकवचनम्। अथ अव्ययः वसन्तः अकारांत पुल्लिंग प्रथम विभक्ति एकवचनम्। च अव्ययः ग्रीष्मः अकारांत पुल्लिंग प्रथम विभक्ति एकवचनम्। वर्षाः अकारांत स्त्रीलिंग प्रथम विभक्ति एकवचनम्। शरत् तकारांत पुल्लिंग प्रथम विभक्ति एकवचनम्। हिमः अकारांत पुल्लिंग प्रथम विभक्ति एकवचनम्। शिशिराद्याः अकारांत पुल्लिंग प्रथम विभक्ति एकवचनम्। आदानम् अकारांत नपुंसकलिंग प्रथम विभक्ति एकवचनम्। बलम् अकारांत नपुंसकलिंग प्रथम विभक्ति एकवचनम्। त्रिभिः इकारांत पुल्लिंग तृतीय विभक्ति बहुवचनम्। तैः दकारांत पुल्लिंग तृतीय विभक्ति बहुवचनम्। तु अव्ययः अयनम् अकारांत नपुंसकलिंग प्रथम विभक्ति एकवचनम्। उत्तरम् अकारांत नपुंसकलिंग प्रथम विभक्ति एकवचनम्। नृणाम् ऋकारांत षष्ठी विभक्ति बहुवचनम्। बलम् अकारांत नपुंसकलिंग प्रथम विभक्ति एकवचनम्। पदार्थः मासैः with the months द्विसंख्यैः with the combination of 2 months। माघाद्यैः begins with Magha Masa, Kramad, respectively or in order. Shat Ritavaha, the 6 seasons. Smritaha, should be remembered. Shishira, winter. Atha,
After that, Vasantaha, spring, Cha, and Grishma, summer season, Varsha, rain, Sharat, autumn season, Hemanta, Hemanta season. Shishiradhyaha begins with Shishira, Tribihi, with the three of them, Taihi, with them, two, but, Vidyad, should know, Ayanam, movement or travel, Uttaram, in the northern hemisphere, Adanam, taking away, Cha, and Tat, that, Adate, receives, Nirnam, of the human beings, Pratidinam, every day, Balam, physical strength. Anvayaha Maghadhyaihi Dvisankhaihi Masaihi Shishiraha Atha Vasantaha Grishmaha Varsha Sharadhimaha Cha Shadritavaha Kramad Smritaha Bhavanti Taihi Shishiradhyaha Tribihi Tu Uttaram Ayanam Vidyad Tat Adananja Tada Pratidinam Nranam Balam Adatte. Arthaha. The 2 months combination begins with Magha are said to be remembered as the 6 seasons. The 3 seasons combination begins with Shishira should be understood as the movement of the sun in northern hemisphere. That is known as Adana Kala, means the time when nature takes away. At that time, the strength of the human being is taken away by nature. Shishira, Vasanta and Grishma. The sun moves in the northern hemisphere at this time. Sun will be most powerful. The atmosphere will be more dry, and it is known as the time when the nature takes away the strength of the people, Adanam. People lose their strength every day.